हिरण्याक्षे पौत्रीप्रवरवपुषा देवभवदा हदे शोकक्रोधग्रभिदधृतिः एतस्य सहजः हिरण्यप्रारम्भः कशिपुः अमरारादिसदसि प्रतिज्ञाम् आतेने तव किल वदार्थं मुररिपो हिरण्याक्षे पौत्रीप्रवरवपुषा देवभवदा हदे शोकक्रोध ग्लभिदधृतिरेतस्य सहज हिरण्यप्रारम्भकशिपुरमरारादिसदसि प्रतिज्ञामातेने तव किल वदार्थं मुररिपो विधातारं घोरं सह गलु तपसित्वा न चिरतः पुरः साक्षात् कुर्वन् सुरनरमृगाद्यैः अनिधनं वरं लब्ध्वा दृप्तः जगद् इह भवन्नायकम् इदं परिक्षुन्दन् इन्द्राद् अहरद दिवं त्वाम् अगणयन् विधातारं घोरं सदलु तपसित्वा न चिरतः पुरः साक्षात् कुर्वन् सुरनरमृगाद्यैरनिधनं वरं लब्ध्वा दृप्तो जगदिह भवन्नायकमिदं परिक्षुन्दन्निन्द्रात् अहरददिवं त्वाम् अगणयन् निहन्तुं त्वां भूयः तव पदम् अवाप्तस्य च रिपोः बहिः दृष्टेः अन्तर्दधितहृदये सूक्ष्मवपुषा नदन् उच्चैः तत्र अपि अखिलभुवनान्ते च मृगयन् भिया यादं मत्वा सह गलु जितकाशी निववृते निहन्तुं त्वां भूय तव पदमवाप्तस्य जरिभो बहिर्दृष्टेरन्तर्दधितहृदये सूक्ष्मवपुषा नदन्नुच्चैतत्रापि अखिलभुवनान्ते च मृगयन् भियायादं मत्वा सगलु जितकाशी निववृते ततः अस्य प्रह्लादः समजनि सुतः गर्भवसतौ मुनेः वीणापाणेः अधिगतभवत् भक्तिमहिमा सह वै जात्या दैत्यः शिशुः अपि समेत्य त्वयि रतिं गतः त्वद्भक्तानां वरद परम उदाहरणदां तदोस्य प्रह्लाद समजनिसुतो गर्भवसदौ मुनेर्वीणापाणे अधिगतभवद्भक्तिमहिमा स वै जात्या दैत्य शिशु अभिसमेत्य त्वयि रतिं गतत्वद्भक्तानां वरद परमोदाहरणदाम्
सुरारीणां हास्यं तव चरणदास्यं निजसुदे सह दृष्ट्वा दुष्टात्मा गुरुभिः अशिशिक्षद चिरम् अमुं गुरुप्रोक्तं च असौ इदम् अभद्राय दृढम् इति अपाकुर्वन् सर्वं तव चरणभक्त्या एव ववृदे। सुरारीणां हास्यं तव चरणदास्यं निजसुदे सदृष्ट्वा दुष्टात्मा गुरुभिः अशिशिक्षच्चिरममुम् गुरुप्रोक्तं चासौ इदम् अभद्राय दृढमिति अपाकुर्वन् सर्वं तव चरणभक्त्यैव ववृदे। अधीतेषु श्रेष्ठं किम् इति परिपृष्टे अध तनये भवल्भक्तिं वर्याम् अभिगदति पर्याकुलधृतिः गुरुभ्यः रोषित्वा सहजम् अधिः अस्य इति अभिविदन् वदोपायान् अस्मिन् व्यदनुद भवत्पादशरणे। अधीतेषु श्रेष्ठं किमिति परिपृष्टेद तनये भवल्भक्तिं वर्याम् अभिगदति पर्याकुलधृते गुरुभ्यो रोषित्वा सहजमधिरस्येदि अभिविदन् वदोपायान् अस्मिन् व्यदनुद भवल्पादशरणे। सः शूलैः आविद्धः सुबहुमदितः दिग्गजगणैः महासर्पैः दष्टः अपि अनशनगराहारविदुतः गिरीन्द्रावक्षिप्तः अपि अहः परमात्मन् अयि विभो त्वयि न्यस्तात्मत्वाद् किमपि न निपीडाम् अभजत। सशूलैराविद्ध सुबहुमदितो दिग्गजगणे महासर्पैदष्टोभिः अनशनगराहारविदुतः गिरीन्द्रावक्षिप्तोभिः अहः परमात्मन् अयि विभो त्वयि न्यस्तात्मत्वात् किमपि न निपीडाम् अभजत। ततः शङ्काविष्टः सः पुनः अतिदुष्टः अस्य जनकः गुरु उक्त्या तद् गेहे किल वरुणपाशैः तम् अरुणद गुरोः च असान्निध्ये सः पुनः अनुगान् दैत्यतनयान् भवल्भक्तेः तत्त्वं परमम् अभिविज्ञानम् अशिषद। ततः स पुनः अतिदुष्टोऽस्य जनको गुरुक्त्या तद्गेहे किल वरुणपाशैस्तमरुण गुरोश्चासान्निध्ये स पुनः अनुगान् दैत्यतनयान् भवल्भक्तेस्तत्त्वं परममभिविज्ञानमशिषत्। पिता शृण्वन् बालप्रगरम् अखिलं त्वद् स्तुतिपरं रुषान्तः प्राहैनं कुलहदक कः ते बलम् इति बलं मे वैकुण्ठः तव च जगदां च
अपि सः बलं सः एव त्रैलोक्यं सकलम् इति धीरः अयम् अगदीत्। पिता शृण्वन् बालप्रघरमखिलं त्वत्स्तुतिपरम् रुषान्तप्राहैणं कुलहदगकस्ते बलमिति। बलं मे वैकुण्ठ तव जगदां चापि सबलं स एव त्रैलोक्यं सकलमिति धीरोऽयमगदीत्। अरे क्व असौ सकल जगदात्मा हरि इति प्रविन्दे स्म स्तम्भं चलितकरवाळो दिदिसुतः अतः पश्चाद् विष्णो न हि वदितुम् ईशः अस्मि सहसा कृपात्मन् विश्वात्मन् पवनपुरवासिं मृडय माम्। हरे क्वासौ सकल जगदात्मा हरि इति प्रविन्दे स्म स्तम्भं चलितकरवाळो दिदिसुध अतः पश्चाद् विष्णो न हि वदितुम् ईशोऽस्मि सहसा कृपात्मन् विश्वात्मन् पवनपुरवासिं मृडय माम्।